नवमी कक्षा काव्यशास्त्र विनोदः कंठस्थीकरणार्थं रेसिटेशन। साक्षरा विपरीताश्चेत् राक्षसा एव केवलम् सरसो विपरीतोऽपि सरसत्वं न मुच्यते। वृक्षाग्रवासी न च पक्षिराजः त्रिनेत्रधारी न च शूलपाणिः त्वग्वस्त्रधारी न च सिद्धयोगी जलं च बिभ्रन्न घटो न मेघः। तातेन कथितं पुत्र पत्रं लिख ममाज्ञया न तेन लिखितं पत्रं पितुराज्ञा न लङ्घिता। न तस्यादिर्न तस्यान्तः यो मध्ये तस्य तिष्ठति तवाप्यस्ति ममाप्यस्ति यो जानाति स पण्डितः। गङ्गायाश्चञ्चलतरे वारिणी प्रतिबिम्बितं शोभते तारकायुक्तं च तच्चन्द्रं नभस्थलम्। धन्यवादः।